नमस्ते शुभसन्ध्या। अद्य वयं काण्ट्राक्ट् टीचर् विंशति एकविंशतिवर्षस्य संस्कृतविद्यार्थीनां कृते एकम् अभ्यासपत्रस्य व्यवस्थां कृतवन्तः। अत्र वयम् अद्य 30 प्रश्नानां सम्यक् रूपेण अभ्यासं कुर्मः। एते प्रश्नाः परीक्षोपयोगिनः सन्ति, अतः भवन्तः सर्वे एतस्य प्रश्नपत्रस्य अभ्यासं कुर्वन्तु। प्रारम्भं कुर्मः इदानीम्। अत्र अस्माकं संस्कृतव्याकरणसम्बन्धीय प्रश्नाः सन्ति, संस्कृतपद्यसम्बन्धी अर्थात् श्लोकसन्दर्भात् अपि प्रश्नाः सन्ति, पुनश्च संस्कृतशिक्षणसन्दर्भात् अपि प्रश्नाः सन्ति। अद्य वयम् एषु त्रिषु विषयेषु एव चर्चां कुर्मः। प्रश्नः अस्ति वेदाः सन्ति। प्रश्नः वर्तते वेदाः सन्ति चत्वारि चतस्रः चत्वारः चतुरः। अत्र चतुर्शब्दस्य एव त्रयाणां लिङ्गानां विषये ज्ञानम् अस्ति। चत्वारि चतस्रः चत्वारः। चत्वारि नपुंसकलिङ्गे भवति, चतस्रः स्त्रीलिङ्गे भवति, पुल्लिङ्गे चत्वारः। अतः विशेष्य विशेषणानुसारम् अत्र भवति चत्वारः वेदः। अतः समीचीनम् उत्तरं भवति चत्वारः इति। चत्वारः वेदाः सन्ति। अत्र चतुर् अर्थात् अत्र अर्थं भवति चालाकी इति भवति। यः बहु धूर्तः भवति तस्य विषये एव अत्र वक्तव्यं भवति। अतः चत्वारः वेदाः सन्ति। अग्रिमः प्रश्नः, ये उत्तरं जानन्ति तत्र चाट् बाक्स् मध्ये अपि लिखितुम् अर्हन्ति। उच्चारणशिक्षणस्य कृते सर्वाधिकमहत्त्वपूर्णपद्धतिः अस्ति। उच्चारणशिक्षणाय सर्वगुरुत्वपूर्णपद्धतिः का वा महत्त्वपूर्णपद्धतिः का? अभ्यासपद्धतिः, द्वितीय अस्ति संशोधनपद्धतिः, अनुकरणपद्धतिः, वाक्यसंशोधनपद्धतिः। एताः चतस्रः पद्धतीनां विषये अत्र उल्लिखितः अस्ति। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। उच्चारणशिक्षणनिमित्तं सर्वमहत्त्वपूर्णपद्धतिः का? उच्चारणम् अर्थात् भाषणकौशलस्य विकासम् इति अपि वक्तुम् अर्हामः। भाषणकौशलस्य विकासाय अथवा उच्चारणशिक्षणाय बहु महत्त्वपूर्णपद्धतिः का भवति? अत्र समीचीनम् उत्तरं भवति अनुकरणपद्धतिः। अनुकरणपद्धतिद्वारा जनाः उच्चारणशिक्षणस्य अभ्यासं कर्तुम् अर्हन्ति। उदाहरणम् एकम् अत्र स्थापयामि। यदा बालाः लघु भवन्ति, शिशुः भवन्ति, शिशवः यथा माता पिता वदन्ति तथैव अनुकरणं कृत्वा वदन्ति। अतः उच्चारणशिक्षणाय सर्व उत्कृष्टतमपद्धतिः भवति अनुकरणपद्धतिः। अनुकरणं कृत्वा एव वयम् उच्चारणपाठं पाठयितुं शक्नुमः। अग्रिमः प्रश्नः अस्ति अध्यापकस्य वास्तविककार्यं किं स्यात्? अध्यापकस्य मुख्यं कार्यं किं भवेत्? यथा अस्माकम् उत्कलप्रदेशे भवति शिक्षकाः पाकादिकार्यं कुर्वन्ति, पाठयन्ति, एतत् सर्वम् अस्ति। यथा जनगणनासमये भागं ग्रहणं कुर्वन्ति, निर्वाचनसमये भागं ग्रहणं कुर्वन्ति। एतत् सर्वं शिक्षकस्य कार्यं वा शिक्षकस्य वास्तविककार्यं किं भवेत्? एतत्तु सर्वं भवति अनौपचारिककार्यं, किन्तु शिक्षकस्य वास्तविककार्यं किं भवेत्? परीक्षाक्रमाङ्कहरणं, शिक्षाक्रमाङ्कहरणं, परीक्षासु छात्राणाम् उत्तराणां मूल्याङ्कनं, छात्राणाम् अनुशासनहीनतया नियन्त्रणं, तृतीय अस्ति छात्रप्रगतिप्रतिभायाः यथासाध्यं विकाससम्पादनं। चत्वारः विकल्पाः सन्ति। प्रत्येकस्य उदाहरणं वयं पश्यामः। प्रथमविकल्पः अस्ति शिक्षाक्रमाङ्कहरणं। शिक्षायाः विनाशकरणीयं शिक्षकस्य दायित्वं वा अध्यापकस्य दायित्वं वा? न। परीक्षासु छात्राणाम् उत्तराणां मूल्याङ्कनं केवलं वास्तविककार्यम् अस्ति वा? प्रश्नोत्तरपत्राणाम् एव संशोधनं? तदपि नास्ति। छात्राणाम् अनुशासनहीनतया नियन्त्रणम्। अनुशासनं परित्यज्य छात्राणां ताडनं भर्त्सना इत्यादि करणीयं, दण्डप्रदानम्, एतत् कार्यं वा? न। तर्हि मुख्यं किमस्ति? छात्रप्रगतिप्रतिभायाः यथासाध्यं विकासं। यथा छात्राणां प्रगतिः भविष्यति, यथा छात्राणां विकासः भविष्यति, अन्तर्निहितप्रतिभायाः यथा विकासः भविष्यति, अतः एतदर्थम् अस्माकं अध्यापकस्य कार्यं भवति। अतः अध्यापकस्य वास्तविककार्यं छात्रप्रगतिप्रतिभायाः यथासाध्यविकाससम्पादनम् इति। अग्रे पश्यामः। व्याकरणस्य प्रमुखं कार्यम् अस्ति। व्याकरणशिक्षणस्य प्रमुखं कार्यं किम् अस्ति? किमर्थं वयं व्याकरणं पाठयामः? समाजस्थापना, धर्मप्रधानता, भाषायाः विश्लेषणम्, अर्थस्य संश्लेषणम्।
वयं किमर्थं व्याकरणं पाठयामः? अस्माकं व्याकरणपाठनस्य मुख्यं लक्ष्यं किम् अस्ति? प्रथमविकल्पद्वयं न भवति। भाषा यदा कश्चन जानाति तदा एव सः तस्याः भाषायाः व्याकरणम् अपि ज्ञातुं शक्नोति। अतः अत्र समीचीनं विकल्पः भवति, भाषायाः विश्लेषणाय एव वयं व्याकरणं पाठयामः। व्याकरणस्य मुख्यं कार्यं भाषायाः विश्लेषणं करोति सः। शिक्षायाः मुख्यकार्यं किं? वयं किमर्थं शिक्षां दद्मः? अस्माकं शिक्षाप्रदानस्य मुख्यं कार्यं किम्? उपाधिप्रदानम् अर्थात् डिग्री प्रदानं केवलं पाठयामः, अनन्तरं प्रमाणपत्रं दद्मः, अथवा चरित्रनिर्माणम्, अग्रिमकक्षाप्रवेश, अग्रिमकक्षा अर्थात् पुनश्च अग्रे प्रेषयामः, इतोपि नूतनकक्षां प्रति प्रेषयामः। यदि कश्चन षष्ठीकक्षां पठति चेत् पाठयित्वा पुनश्च अष्टमीकक्षां प्रति प्रेषयामः, सा अस्ति, अथवा किमपि न। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। अस्माकं शिक्षायाः मुख्य उद्देश्यं किं? किं लक्ष्यम् अस्ति अस्माकं शिक्षायाः? अस्माकं ज्ञानप्रदानस्य मुख्यं लक्ष्यं भवति चरित्रनिर्माणं। चरित्रनिर्माणाय एव वयं शिक्षां दद्मः। इदानीम् एकः पद्यभागः अस्ति, अत्र कानिचन सुभाषितानि सन्ति, तस्मात् सन्दर्भात् केचन प्रश्नाः सन्ति, तान् इदानीं वयम् अभ्यासं कुर्मः। सुभाषितं वदामि, भवन्तः अपि पश्यन्तु, अनन्तरं प्रश्नोत्तराणाम् अभ्यासं कुर्मः। विद्या ददाति विनयं, विद्या ददाति वित्तं, विद्या सदा जनानां विमलं करोति चित्तं, विद्या तनोति कीर्ति, विद्या तनोति मानं, विद्या नरं समाजे कुरुते सदा प्रधानं, विद्या निहन्ति दोषं, विद्या निहन्ति भारं, दूरीकरोति विद्या सकलो मनोविकारं, विद्या न राजहार्या, विद्या न चोरहार्या, विद्या कदापि लोके नहि बन्धुभिः विभाज्या। अर्थमपि सरलरूपेण वदामि। विद्या विनयं ददाति, वित्तम् अर्थात् धनम् अपि विद्या एव ददाति। विद्याद्वारा ज्ञानद्वारा वयं विनयं प्राप्नुमः, धनम् अपि प्राप्नुमः। विद्या सदा सर्वदा जनानां चित्तम् अर्थात् मनं, विमलम् अर्थात् पवित्रं करोति। विद्या तनोति कीर्ति, विद्या तनोति मानं, विद्याद्वारा वयं कीर्तिम् अपि प्राप्नुमः, मानं सम्मानम् अपि प्राप्नुमः। विद्या नरं समाजे कुरुते सदा प्रधानं, विद्याद्वारा जनाः समाजे स्वस्य प्राधान्यम् अपि वर्धयन्ति। विद्या निहन्ति दोषं, विद्या निहन्ति भारं, विद्याद्वारा वयम् अस्माकं दोषान् अपि दूरं कर्तुं शक्नुमः। निहन्ति अर्थात् निवारणं, निष्कासनं कर्तुं शक्नुमः, भारम् अपि न्यूनं कर्तुं शक्नुमः। विद्या दूरीकरोति विद्या सकलो मनोविकारं, ज्ञानद्वारा विद्याद्वारा मनसु ये विकाराः सन्ति, असमीचीनचिन्तनानि सन्ति, तानि अपि अनया विद्याद्वारा एव दूरीभवन्ति। विद्या न राजहार्या, विद्या न चोरहार्या, विद्या कदापि लोके नहि बन्धुभिः विभाज्या। विद्यां राजा हरणं कृत्वा न नेष्यति, चोरो अपि हरणं कृत्वा न नेष्यति। एषा विद्या बन्धुभिः अर्थात् बन्धुद्वारा अपि विभाजनम् अपि न भविष्यति। अतः एतत् सुभाषितमासीत्। इदानीं प्रश्नोत्तराणाम् अभ्यासं कुर्मः। पद्यांशे कस्य महत्त्वं कथितम् अस्ति? अर्थात् पूर्वपद्यांशे कस्य महत्त्वं वर्णितः अस्ति? सरलः प्रश्नः। प्रधानस्य बन्धूनां विद्यायाः दोषस्य। अस्यां पद्यांशे विद्यायाः महत्त्वविषये एव कथितम् अस्ति। बहु सरलः प्रश्नः अस्ति। अग्रे पश्यामः। विद्या जनानां किं विमलं करोति? विमलम् अर्थात् निर्मलं करोति। विद्या जनानां किं निर्मलं करोति? चित्तं, कर्णो, उदरं, दन्तं। विद्या अस्माकं किं विमलम् अर्थात् निर्मलं करोति? विद्या उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। विद्याद्वारा मनुष्याणां चित्तं विमलं भवति। चित्तम् अर्थात् मनः अस्माकं सर्वदा किं भवति? निर्मलं भवति। बन्धुभिः पर्यायवाची पदं चिन्वतु। बन्धुभिः शब्दस्य पर्यायवाची शब्दः कः अस्ति? पद्ये यद् बन्धुभिः इति शब्दः अस्ति तस्य पर्यायवाची शब्दः कः? आत्मीयः, मित्रं, सहोदरः, पुनश्च ABC च। अत्र समीचीनम् उत्तरं किम्? भवन्तः अपि उत्तरं वक्तुम् अर्हन्ति। अत्यन्तः सरलः प्रश्नः एव। बन्धुभिः
बन्धुभिः शब्दस्य प्रातिपदिकं भवति बन्धुः इति आगच्छति एव। एतस्य आत्मीयः इति भवति, मित्रमपि भवति, सहोदरः अपि भवति। अतः अत्र समीचीनम् उत्तरं भवति ए बि सि च। अतः अन्तिमविकल्पः एव डी विकल्पः एव समीचीनम् अत्र अस्ति। अस्तु, इदानीम् अग्रे पश्यामः। उपसर्गरहितपदम् अस्ति। उपसर्गरहित अर्थात् उपसर्ग विना यः पदम् अस्ति सः कः उपसर्गरहितपदं किम्? अस्माकं 22 उपसर्गाः सन्ति। ते च वर्तन्ते प्र, पर, अप, सम, अनु, अब, निस्, निर्, दुस्, दुर्, बि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उत्, उप। एते अस्माकं 22 उपसर्गाः सन्ति। निम्नोक्तो ये 4 विकल्पाः सन्ति, एतेषु पदेषु कः कुत्र अस्माकं उपसर्गस्य प्रयोगः नास्ति इति अत्र प्रश्नः अस्ति। आलोच्य पश्यन्तु, उत्तरं ये जानन्ति अधोभागे लिखन्तु कमेण्ट् बाक्स् मध्ये। प्रत्येकस्य विकल्पस्य किञ्चित् मूल्याङ्कनं कुर्मः। आलोच्य अत्र आङ् उपसर्गः अस्ति, आलोच्य मध्ये आङ् उपसर्गे अस्ति। अन्वेषणात् अनु उपसर्गः आगच्छति। तथैव अन्वेषयति अत्रापि अनु उपसर्गः एव आगच्छति। किन्तु परागः पश्यन्तु, अत्र उपसर्गः नास्ति। रागः इति अत्र एव मूलशब्दम् अस्ति, किन्तु प इति कुत्रापि अस्माकम् उपसर्गः नास्ति। अतः अत्र समीचीनम् उत्तरं भवति परागः इति। पराग इति शब्दे अस्माकं किम् अस्ति? उपसर्गस्य प्रयोगः न भवति। व्याकरणम् इत्यत्र कः प्रत्ययः? अत्यन्तसरलाः प्रश्नाः सन्ति, व्याकरणसम्बन्धीयप्रश्नाः। व्याकरणम् इत्यत्र कः प्रत्ययः? ल्यूट्, अनम्, यु, णुप्। उत्तरम् अत्यन्तसरलः भवति। ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। अन्येषां कृते अपि अहम् अत्र लिखामि। व्याकरणम् इत्यत्र ल्यूट् प्रत्ययः भवति। व्याकरणं बि आङ् कृ प्लस् ल्यूट्। अत्र किञ्चित् सम्यक्तया न भवति, पुनरेकवारम् अत्र लिखामि। बि आङ् ल्यूट् एतयोः प्रयोगे एव बि, पुनरेकवारं प्रयासं कुर्मः। बि पुनश्च आङ् पुनश्च कृ अनन्तरम् अस्ति ल्यूट्। एतेषां प्रत्ययानां प्रयोगे एव व्याकरणमिति शब्दः भवति। अग्रे पश्यामः। समीचीनम् उत्तरं भवति ल्यूट् प्रत्ययः। अग्रिमप्रश्नः। शिक्षाक्षेत्रे इत्यत्र समासविग्रहः अस्ति। शिक्षाक्षेत्रे यत् पदम् अस्ति अत्र समासः विग्रहवाक्यं किम् अस्ति? शिक्षायां क्षेत्रे, शिक्षाक्षेत्रे, शिक्षाक्षेत्रे, शिक्षायाः क्षेत्रे। प्रायः द्वितीय-तृतीयविकल्पः समानः एव। उत्तरं ये जानन्ति लिखन्तु एव। शिक्षाक्षेत्रे अत्र समासः विग्रहवाक्यं किं भवति? शिक्षाक्षेत्रे अत्र समीचीनम् उत्तरं भवति शिक्षायाः क्षेत्रे। षष्ठीतत्पुरुषसमासः एव आगच्छति। शिक्षायाः क्षेत्रे, शिक्षाक्षेत्रे। अग्रिमं प्रश्नं प्रति गच्छामः। सिद्धेत्वत् इत्यस्य सन्धिविच्छेदः करणीयः। व्याकरणसम्बन्धीयप्रश्नः। सिद्धेत्वत् इत्यत्र सन्धिविच्छेदं करणीयः। सिद्धयत्वयुक्त एतत्, सिद्धयुक्त एतत्, सिद्ध्ययुक्त एतत्, सिद्ध्यतुयुक्त एतत्। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। एतस्य समीचीनम् उत्तरं ये जानन्ति। अत्र पश्यन्तु, उकारात् परं यदि अन्यस्वरवर्णः आगच्छति एतयोः मेलनं भूत्वा ब इति आगच्छति। अतः एतत् सूत्रानुसारम् अत्र समीचीनम् उत्तरं भवति सिद्ध्यतुयुक्त एतत्। तु इत्यस्य ब भवति, अनन्तरम् ए आगच्छति, उभयोः मिलित्वा वे इति भवति। पुनश्च पूर्ववर्ण त इत्येन त हलन्तेन सह बे मिलित्वा त्वे इति भवति। अग्रिमं प्रश्नं प्रति गच्छामः। शिष्यः इत्यस्मिन् पदे प्रत्ययः अस्ति। यत् प्रत्ययः, अण्यत् प्रत्ययः, लबुन् प्रत्ययः, क्यप् प्रत्ययः। अत्र समीचीनविकल्पः भवति क्यप् प्रत्ययः। शिष्यः इत्यस्मिन् पदे प्रत्ययः भवति क्यप् प्रत्ययः। अग्रिमप्रश्नः पुनश्च परिभाषाप्रकरणात् एव अस्ति, संज्ञाप्रकरणात्। ईषत् स्पष्टं भवति। अस्माकं ये वर्णाः सन्ति, कः वर्णः ईषत् स्पष्टं भवति? उष्माणाम् अन्तःस्थानात् स्वराणां कोऽपि न। एतस्यापि समीचीनम् उत्तरं भवति वि विकल्पः। अन्तःस्थानं
वर्णाः ये सन्ति ते ईषत् स्पष्टं भवति। उपमध्यमान्याम् उपमध्यमान्यानां कंठः कंठतालु ओष्ठः तालु। प्रश्नस्य अर्थम् अवगच्छामः। उपमध्ये अर्थात् पवर्गस्य उच्चारणस्थानं कुत्र अस्ति इति सरलः प्रश्नः अस्ति, अत्यन्त सरलः प्रश्नः। परिभाषा प्रकरणात् संज्ञा प्रकरणात् एव अयं प्रश्नः अस्ति। उपमध्यमान्यानाम् अर्थात् पवर्गस्य उच्चारणस्थानं कुत्र भवति? कंठ्यात् क वर्गः, कंठात् अस्माकं क वर्गस्य उच्चारणं भवति, अतः कंठः तु न भवति। कंठः न भवति अतः कंठतालु अपि न भवति। कंठतालु एतयोः न भवति अतः तालु अपि न भवति। अतः अत्र समीचीनम् उत्तरं भवति ओष्ठः। ओष्ठात् एव पवर्गस्य उच्चारणं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। रुच्यर्थानां धातूनां प्रयोगे कस्य संप्रदानं संज्ञा भवति? कस्य संप्रदान संज्ञा स्यात्? क्षम्यतां, रुच्यार्थानां धातूनां प्रयोगे कस्य संप्रदान संज्ञा स्यात्? सूत्रमस्ति, चतुर्थी विभक्तियुक्त सूत्रं वर्तते। प्रियमाणस्य ज्ञानमानस्य ईप्सितं न कोऽपि। ये उत्तरं जानन्ति कमेंट बॉक्स मध्ये लिखितुम् अर्हन्ति। रुच्यार्थानां धातूनां प्रयोगे कस्य संप्रदान संज्ञा भवति? रुच्यर्थं धातूनां योगे म्रियमाणस्य यस्मै रुचि भवति तत्र एव संप्रदान भवति। यथा बालकाय दधि रोचते, अत्र बालक इति शब्दे एव चतुर्थी विभक्ति भवति, अर्थात् यस्मै म्रियमाण भवति तत्र एव चतुर्थी विभक्ति भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अध्यापकः कीदृशः भवेत्? एकः अध्यापकः कीदृशः भवेत्? राजनीतिज्ञः, वार्तासम्पादकः, सामान्य कर्मचारी, क्षम्यतां स्वार्थसम्पादकः। राजनीतिज्ञः, स्वार्थसम्पादकः, सामान्य कर्मचारी, पुनश्च ज्ञानवान्। सरलः प्रश्नः अस्ति। यः कोऽपि शिक्षकः भवितुम् इच्छति, अतः सः राजनीतिज्ञः न भवेत्। यदि राजनीतिज्ञः भवति चेत् शिक्षाविषये न चिन्तयति। स्वार्थसम्पादनाय केवलं कार्यं करोति चेत् छात्राणाम् उन्नतिविषये कदापि न चिन्तयति। सामान्य कर्मचारी भवति चेत् अपि अन्येषाम् आदेशस्य पालनं करोति। अतः अत्र समीचीनम् उत्तरं भवति ज्ञानवान्। यदि एकः शिक्षकः अध्यापकः ज्ञानवान् भवति तेन किं भवति? अन्येषाम् उपकारः कर्तुं सः अर्हति। अतः अध्यापकः ज्ञानवान् भवेत्। अग्रिमः प्रश्नः। कक्षायां समीचीनं वातावरणं कदा निर्मितं भवति? कस्मिन् समये कक्षायां वयं समीचीनं वातावरणं संस्थापयितुं शक्नुमः? यदा छात्रः शिक्षकेभ्यः बिभेति, यदा शिक्षकः सम्यक् पाठयन्ति, यदा छात्राः शान्तः भवन्ति, यदा छात्राः स्वतन्त्रता भवन्ति। कक्षायाः समीचीनं कदा भवति? अस्माकं कक्षा कदा समीचीनं भवति? यदि छात्राः भयं कुर्वन्ति चेत् कक्षा कदापि समीचीनं न भवति। अतः अयं विकल्पः सम्यक् नास्ति। पुनश्च अस्ति, यदि शिक्षकः सम्यक् रूपेण पाठयति चेत् छात्राः सम्यक् रूपेण शृण्वन्ति। तृतीयविकल्पः अस्ति, यदा छात्राः शान्ताः भवन्ति। यदि छात्राः शान्तेन उपविशन्ति तर्हि तेषाम् अवबोधनं न भवति। तेषां बोधनं न भवति, एतस्मात् कारणात् ते शान्ताः भवन्ति। यदा छात्राः स्वतन्त्रता भवन्ति, यदा छात्राः स्वतन्त्रः भवन्ति तदापि ते कस्यापि वार्तां न शृण्वन्ति। अतः अत्र समीचीनविकल्पः अस्ति, यदा शिक्षकाः सम्यक् पाठयन्ति तदा छात्राः सम्यक् रूपेण तिष्ठन्ति, कक्षा अपि अस्माकं समीचीनं भवति। यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? यदा छात्रः उत्तरं वक्तुं न समर्थः भवति तदा अस्माकं किं करणीयम्? अत्र विकल्पान् वयं पश्यामः। स्वयम् उत्तरेत्। यदि छात्रः उत्तरं न वदति चेत् तदा शिक्षकः स्वयम् उत्तरं वदति। अथवा छात्राय मानसिकदण्डं स्यात्। मानसिकदण्डम् अर्थात् मानसिकरूपेण किमपि भर्त्सनम् इत्यादिकं करोति तदेव भवति मानसिकदण्डं। छात्रस्य अनुत्तरकारणं ज्ञातुम् आदिशेत्। छात्रः किमर्थं न उक्तवान्, किमर्थं सः एतस्य प्रश्नस्य उत्तरं वक्तुं न समर्थः भवति, एतस्मिन् विषये सः चिन्तयति। अन्यान् छात्रान् उत्तरितुम् आदिशेत्। अतः अत्र चत्वारः विकल्पाः सन्ति। भवन्तः अपि अत्र समुचितं विकल्पमपि चेतुम् अर्हन्ति। ये उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। यदा छात्रः सम्यक् उत्तरं न वदति तदा शिक्षकः किं करोति? स उत्तरं किमर्थं न उक्तवान्
तस्य उत्तरं ज्ञातुं सः चिन्तयति। सः किमर्थम् उत्तरं न उक्तवान्, तस्य का समस्या अस्ति, एतस्मिन् विषये ज्ञातुं सः प्रयत्नं करोति। अग्रिमः आगमनपद्धत्याः प्रथमसोपानम् अस्ति किमस्ति व्याकरणं, सूत्रम्, उदाहरणं, नियमः। आगमनपद्धति कदाचित् केचन चिन्तयन्ति आगमनपद्धति तु काण्ट्राक्ट् टीचर् मध्ये नियमः नास्ति एव, किन्तु आगमनपद्धत्याः अन्य नाम अस्ति आरोहपद्धति। आरोहपद्धत्या एव अन्य नाम अस्ति आगमनपद्धति। अतः आगमनपद्धत्याः प्रथमं सोपानं किम्? आगमनपद्धत्याः प्रथमं सोपानं भवति उदाहरणम्। आरोहपद्धत्या अपि प्रथमसोपानं भवति उदाहरणम्, अनन्तरं निरीक्षणं, पुनश्च नियमनिर्धारणम्, अन्ते अस्ति मूल्याङ्कनम्। एवं प्रकारेण आरोहपद्धतिः एव व्याकरणशिक्षादाने एव चलति। अतः अत्र समीचीनम् उत्तरं भवति उदाहरणम् इति। अग्रिमः प्रश्नं प्रति गच्छामः। वादविवादपद्धत्या अपरनाम किम्? वादविवादपद्धतिः एका अस्माकं शिक्षादानक्षेत्रे प्रयोगः भवति। वादविवादपद्धत्याः अन्यनामं किम् अस्ति? अर्थ अवबोधपद्धति, भाष्यपद्धति, अनुकरणपद्धति, सूत्रपद्धति। उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लेखितुम् अर्हन्ति। वादविवादपद्धत्याः अन्यनामं किम्? वादविवादपद्धत्याः अन्यनाम भवति अर्थ अवबोधपद्धति। शास्त्रार्थम् अथवा वादविवाद ज्ञानविषये कदा भवति? यदा एकस्मिन् विषये जनद्वयं सम्पूर्णरूपेण ज्ञानी भवन्ति, तदा एव ते वादविवादं कर्तुम् अर्हन्ति। अतः अत्र समीचीनं विकल्पः भवति अर्थ अवबोधपद्धति। वादविवादपद्धत्याः अन्यनाम अस्ति अर्थ अवबोधपद्धति। यदा अर्थं ते जानन्ति, यदा अर्थस्य अवबोधः तेषां भवति, अनन्तरम् एव ते वादविवादं कर्तुं समर्थाः भवन्ति। अतः समीचीनं विकल्पः अस्ति अर्थ अवबोधपद्धति इति। अग्रिमः प्रश्नः। माण्टेसरी विधि प्रयोगः भवति। माण्टेसरी विधेः प्रयोगः भवति। माण्टेसरी विधि वयं सर्वे जानीमः। ऐसा पद्धति, ऐसा विधि कस्य ज्ञानग्रहणे एव व्यवहारं भवति, कस्मिन् क्षेत्रे व्यवहारं भवति? सस्वरवाचने, लेखनशिक्षणे, मौनवाचने, सर्वम्। अत्यन्तः सरलः प्रश्नः। एतस्य समीचीनम् उत्तरं भवति लेखनशिक्षणे। यदा वयं लेखनकौशलस्य विकासं कर्तुं प्रयत्नं कुर्मः छात्राणां, तदा एव माण्टेसरी विधेः एव प्रयोगं कुर्मः। माण्टेसरी विधिद्वारा छात्राणां मनः, मस्तिष्कः, हस्तः इत्यादि सर्वेषाम् एव प्रयोगः भवति। अतः सर्वदा अस्माकं लेखनकौशलस्य विकासक्षेत्रे माण्टेसरी विधेः एव प्रयोगः करणीयः एव। अग्रिमः प्रश्नः। विन्यासप्रेरणकौशलस्य अपरं नाम अस्ति। विन्यासप्रेषणकौशलस्य अन्यं नामं किम्? प्रश्नोत्तरकौशलं, पुनश्च प्रस्तावनात्मककौशलम्, अन्वेषणप्रधानकौशलं, श्यामपट्टकौशलम्। विन्यासप्रेरणम् अर्थं किम् अस्ति? अहं सामान्यरूपेण वदामि। विन्यास अर्थात् खण्डं कृत्वा वक्तव्यम्, अर्थात् कस्यचित् काठिन्यनिवारणम् इति चिन्तयन्तु। विन्यास अर्थात् यदा शिक्षादानं वयं कुर्मः तदा अस्माकं किं भवति? सर्वकठिनं भवति काठिन्यनिवारणं। छात्राणां काठिन्यनिवारणे एव बहु कष्टं भवति। छात्राः नूतनशब्दानाम् अर्थं न जानन्ति। अतः विन्यासप्रेरणा अर्थात् कष्टशब्दानां संशयस्य समाधानं वयं कुत्र कुर्मः? न श्यामपट्टकौशलेन एव कुर्मः। अतः विन्यासप्रेरणकौशलस्य अपरनाम अस्ति श्यामपट्टकौशलः। श्यामपट्टकौशलद्वारा एव वयं छात्राणां काठिन्यनिवारणं कुर्मः। विन्यासप्रेरणकौशलस्य अन्यनाम श्यामपट्टकौशलम्। अद्यतनशिक्षायाः प्रमुख उद्देश्यं किम्? अर्थात् इदानीन्तनसमाजे या शिक्षाव्यवस्था प्रचलति तस्याः प्रमुखम् उद्देश्यं किम् अस्ति? नागरिकताः विकासः, पुनश्च दण्डदानं, व्यक्तित्वविकासः, सामाजिकसम्प्रेषणं। चत्वारः विकल्पाः सन्ति। इदानीं या शिक्षाव्यवस्था चलति अनया शिक्षाद्वारा अस्माकं किं लक्ष्यम् अस्ति? सामाजिकनागरिकतायाः विकासः, दण्डदानं, व्यक्तित्वविकासः, सामाजिकसम्प्रसारणम्। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। सामाजिकसम्प्रेषणम् एव इदानीन्तनशिक्षायाः मुख्यलक्ष्यम् अस्ति। इदानीम् अस्माकं लक्ष्यं वर्तते कथं जनाः सामाजिकक्षेत्रे सम्यक् रूपेण स्थास्यन्ति, तदेव अस्माकं कश्चन अत्यन्त महत्त्वपूर्ण अंशः अस्ति। भाषाशिक्षणस्य महत्त्वपूर्णविशेषता भवेत्। भाषाशिक्षणस्य महत्त्वपूर्ण उद्देश्यं किम् इति सरलः प्रश्नः। विद्यायाः रुचि, व्याकरणस्य ज्ञानं, शुद्ध उच्चारणं, व्यावहारिकज्ञानं।
भाषाशिक्षणस्य मुख्यं लक्ष्यं किम् अस्ति अस्माकम्? उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लेखितुम् अर्हन्ति। भाषाशिक्षणस्य प्रमुखम् उद्देश्यं किम्? भाषाशिक्षणस्य अत्र समीचीनं सम्यक् लक्ष्यम् अस्माकं भवति शुद्ध उच्चारणं। भाषाद्वारा जनाः स्वस्य भावं कथं प्रकटयिष्यन्ति, अतः अस्माकं मुख्यं लक्ष्यमस्ति भाषाशिक्षणस्य शुद्ध उच्चारणम् इति। अग्रिमं विकल्पं प्रति गच्छामः। अग्रिमविकल्पः अस्ति महाकाव्यं डेस्बद्धं। कश्चन एषः प्रश्नः परीक्षायाम् अपि आसीत्। 20-21 वर्षस्य OSSTT परीक्षा मध्ये 2021 OSSTT मध्ये अपि प्रश्नः आसीत्। महाकाव्यं डेस्बद्धं पद्यगद्यश्रुतिस्मृति इति। अनेन प्रकारेण 4 विकल्पाः सन्ति। अस्माकं महाकाव्यं किम् इति एकवारं चिन्तनीयम्। अस्माकं महाकाव्यं भवति महाभारतं। महाभारतं केन बद्धं? महाभारतं पद्येन बद्धं भवति। पद्यद्वारा एव अस्माकं महाकाव्यं बद्धम् अस्ति। पद्यशिक्षादानस्य विशिष्टम् उद्देश्यं किम्? पद्यशिक्षादानं वयं किमर्थं दद्मः? श्लोकावृत्तिः, रसस्वादानं, बोधशक्तेः उत्पादनं, समीक्षात्मकभावस्य उन्मेषः। पद्यशिक्षणस्य अस्माकं विशिष्टम् उद्देश्यम् अस्ति रसस्वादनं, रसप्राप्तिनिमित्तम् एव वयं किं कुर्मः? पद्यशिक्षादानं कुर्मः। पद्यशिक्षणस्य अस्माकं मुख्यं लक्ष्यमस्ति रसस्वादनं। भारतस्य प्रतिष्ठे द्वे इति वाक्यं कः उक्तवान्? पूर्णवाक्यमस्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। एतद् वाक्यं कः उक्तवान्? मैक्स् मुलर्, मैक्डोनाल्डो, मोनियर विल्सन। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। एतस्य प्रश्नस्य उत्तरं भवति विल्सन महोदयः एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति वाक्यम् उक्तवान्। आर्यभाषा मध्ये अन्तर्भुक्ता अस्ति। अस्माकं या आर्यभाषा अस्ति तत्र कः मुख्यरूपेण संश्लिष्टः अस्ति? तेलुगु, तमिळ्, ओडिया, कन्नड भाषा। उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। आर्यभाषा मध्ये अन्तर्भुक्ता अस्ति ओडिया भाषा। अग्रिमः प्रश्नः आविष्कारपद्धति का अस्माकम् आविष्कारपद्धतिः भवति? आरोहपद्धतिः, प्रत्यक्षपद्धतिः, अवरोहपद्धतिः, परोक्षपद्धतिः। आविष्कारपद्धतिः कस्य अन्य एक नामं भवति? आविष्कारपद्धतिः इत्युक्ते आरोहपद्धतिः भवति। आरोहपद्धत्या एव अन्य नाम भवति आविष्कारपद्धतिः। एतस्य अन्य एकपि नाम अस्ति आरोहपद्धत्या अपि आगमनविधिः इति। एतदासीत् वयम् अद्य अभ्यासं कृतवन्तः। प्रायः 30 प्रश्नानाम् एव चर्चामपि कृतवन्तः। पुनः मिलामः अग्रिमदिवसे। तत्र वयम् इतोपि एकम् अभ्यासप्रश्नपत्रस्य चर्चां कुर्मः, जानीमः प्रत्येकप्रश्नस्य उत्तरं। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः।